घना श्यामाभिरामाकृते विश्वेशं कमलाविलासविलसत् पादारविन्दद्वयम् दैतारिं कमलेन्दुमण्डितमुखम् चक्राब्जहस्तद्वयम् वन्दे श्रीपुरुषोत्तमं प्रतिदिनं लक्ष्मीनिवासालयम् लक्ष्मीनिवासालयम्। सर्वेभ्यो नमो नमः। सुप्रभातम्। मंगलम् अस्तु सर्वेषाम् इति श्री जगदीशः जगन्नाथस्य सविधे प्रार्थयामि। दिशन्तु सन्मे गुरुपाद पांशवः स्वामी विवेकानंद लोक संसदाः स्वाध्याय विभाग पक्षतः समायोजितेस्मिन् प्रात्यहिक श्रीमद् भगवत गीतया सह जागरणमिति कार्यक्रमे समुपस्थिताः महानुभावाः सम्माननीयाः पूज्याः गुरवः विद्वांसः श्रोतारः च सर्वेभ्यो सर्वादौ सभक्तिकं प्रणमाञ्जलिं विनिवेदयामि। अद्य कार्यक्रमस्य शीर्षकं भवति श्रीमद्भगवद्गीतायां सांख्योक्त जडतत्त्वस्वरूपम् इति। अद्य अस्य कार्यक्रमस्य अध्यक्षाः भविष्यन्ति अस्माकं सर्वेषां परिचिताः अस्य कार्यक्रमस्य आधारपुरुषाः भारतीय दर्शनादिशास्त्रे कुतभुरि परिश्रमाः विद्वांसः मम साक्षात् गुरवः श्रीमन्तः प्रोफेसर प्यारिमोहन पट्टनायक महाभागाः मया सश्रद्धं सविनयम् अनुरुध्यन्ते कृपया अध्यक्षासनं स्वीकुर्वन्तु इति। अद्य कार्यक्रमस्य मुख्य प्रतिपाद्य विषयः भवति श्रीमद्भगवद्गीतायां सांख्योक्त जडतत्त्वस्वरूपम् इति। अस्मिन् विषयम् आधारीकृत्य जे महाभागाः प्रवचनं प्रदास्यन्ति ते तु अस्माकं सर्वेषां परिचिताः महान्तः विद्वांसः श्रीमन्तः प्रोफेसर प्रलय कुमार नंद महाभागाः। अनन्तरं धन्यवादार्पणम् अनन्तरं शान्तिपाठेन साकं कार्यक्रमस्य समाप्तिं करिष्यामः। अस्तु सर्वादौ कार्यक्रमस्य निर्विघ्नतया परिसमाप्त्यर्थं मङ्गलाचरणं करिष्यामः। तदर्थं मया अनुरुध्यन्ते केरल प्रदेशस्थाः महान्तः विद्वांसः ज्ञानवृद्धाः श्रीमन्तः नारायण नंबूदिरी महाभागाः मया सश्रद्धं विनिवेद्यन्ते कृपया मंगलाचरणम् उपस्थापयन्तु इति। मन्याः श्रीमन्तः नंबूदिरी महाभागाः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं
सर्वलोकैकनाथम् अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। मन्नाथ श्री जगन्नाथ सद्मद्गुरु श्री जगद्गुरु ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। सर्वेषां सुप्रभातमस्तु। सर्वेभ्यो नमो नमः। धन्यवादाः श्रीमन्ताः नम्बूदरी महाभागाः भवन्ताः सुचारुतया भगवतः प्रार्थनां श्रावितवन्तः। वयं धन्याः कृतकृत्याश्च। स्वामी विवेकानंद लोक संसद पक्षतः नमस्कार पूर्वकं सधन्यवादं सकृतज्ञतां च ज्ञापयामि। भगवत्पाद श्रीमद् शंकराचार्येण उक्तं भगवत गीता किंचिदधीता गंगा जललभ कणिका पीता सकृदपि जस्य मुरारि समर्चा तस्य जमः किं कुरुते चर्चाम्। अधुना अस्य कार्यक्रमस्य मुख्य शीर्षकम् अर्थात श्रीमद् भगवत गीतायां सांख्योक्त जडतत्व स्वरूपमिति विषयम् आधारीकृत्य जे महाभागाः विशेष व्याख्यानं प्रदास्यन्ति ते महाभागाः अस्माकं सर्वेषां परिचिताः। भारतीय दर्शनादि शास्त्रे कृतभुरि परिश्रमाः विद्वांसः अस्माकं स्वामी विवेकानंद लोक संसदः उत्कल प्रान्तस्य उपसभापतयः सन्ति। मम तु साक्षात् गुरवः श्रीमन्तः प्रोफेसर प्रलय कुमार नंद महाभागाः मया सश्रद्धं प्रणमाञ्जलि पुरःसरं विनिवेद्यन्ते। कृपया अद्य दिवसस्य आधार विषयः श्रीमद् भगवत गीतायां सांख्योक्त जडतत्व स्वरूपम् इति विषयम् आधारीकृत्य विशेष व्याख्यानम् उपस्थापयन्ति इति मान्याः गुरवः। सर्वेभ्यो नमो नमः। ओम जं ब्रह्मा मुरणेन्द्र रुद्रमरुतस्तुन्नन्ति दिव्यैस्तवैर्वेदैः संगपदक्रमोपनिषदैः गायन्ति जं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति जं योगिनो यस्यन्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः। उपस्थितेभ्यः सर्वेभ्यः नमस्करोमि। विशेषतः मम गुरवः प्रोफेसर प्यारीमन पट्नायक महोदयाः अद्य सभापत्यं कुर्वन्ति एवं च वयोज्येष्ठ सदस्याः शङ्कर्षण शतपथी महोदयाः ये तावत् प्रातस्मरणं कृतवन्तः केरलतः संयोजिताः सन्ति नारायण महोदयाः एवं च संयोजनं कुर्वन्ति मम छात्राः जयराम मिश्र महोदयाः एवं च कनिष्ठ भ्रातरः धन्यवादार्पणं करिष्यन्ति कैलासचन्द्र नंद महोदयाः मम सहपाठिनः सहपाठिन्यः उमेश चंद्र दास जयश्री षडङ्गी महोदयाः अस्माकं लोकसंसद संगठन संपादकाः प्रोफेसर चित्तरंजन नायक महोदयाः सुचिता मिश्र महोदयाः पद्मा देवी महोदयाः उत्तर प्रदेशतः संयुक्ताः सन्ति अवनीन्द्र महोदयाः अवनीन्द्र मिश्र महोदयाः बिहार प्रदेशतः संयुक्ताः सन्ति गौरी शंकर चौधरी महोदयाः एवं च पश्चिम बंगतः संयोजिताः सन्ति मम साक्षात् छात्राः प्रोफेसर प्रशांत कुमार महला महोदयाः तथा उपस्थिताः ये तावत् सज्जनाः गीता तत्त्वरसपिपासवः सर्वेषां कृते अहं प्रणमामि। अद्य आलोच्य विषय भवति श्रीमद्भगवद्गीतायां सांख्योक्त जडतत्वम्। जानीमः वयं यत् सांख्यशास्त्रे मुख्यतः तत्त्वद्वयं वर्तते जड़ चेतन रूपेण। जड़तत्वमपि मुख्यतः द्विविधम् व्यक्त अव्यक्त भेदेन अव्यक्त पदेन प्रकृतेः ग्रहणम्
एवं च व्यक्तपदेन महदादि त्रैविंश तत्त्वानां ग्रहणं व्यक्त अव्यक्तयोः जडद्रव्यत्वेन परिगणनं सांख्यशास्त्रे दृश्यते। एवं च अपरं तत्त्वं भवति चेतनतत्त्वम् आत्मतत्त्वं पुरुषतत्त्वं वा। अद्य जडतत्त्वविषये एव केवलम् आलोचयिष्यामः। संक्षिप्त जडतत्त्वस्य संपूर्णरूपेण आलोचनं श्रीमद्भगवद्गीतायां वर्तते। तत्र सांख्यमते प्रकृतिः जगतः मूलकारणं भवति। प्रकर्षेण क्रियते जया सा प्रकृति इति व्युत्पत्त्या महदादि त्रैविंशति पदार्थानां जा उत्पादिका सा प्रकृतिः प्रधानं वा तस्य नामान्तरं भवति। प्रकृतिः जडतत्त्वस्य सार्थक संज्ञा भवति। प्रकर्षेण धीयते स्थाप्यते अत्र अखिलं जगत् इति प्रधानम् इति व्युत्पत्त्या सर्वाणि अपि भौतिकतत्त्वानि अस्मिन् लीनतां गच्छन्ति। अतः प्रधानमिति जडतत्त्वस्य नामान्तरम्। प्रकृति नाम प्रकर्षेण क्रियते सर्वं जगत् अनया इति प्रकृतिः, अर्थात् यस्मात् साधनात् इदं समग्रमपि जगत् उत्पद्यते। तथा च प्रधानं नाम प्रकर्षेण धीयते अंतर्लीयते सर्वं जगत् यस्मिन् इति प्रधानं यस्मिन् समग्रमपि जगत् लीयते। एवं मूलभूत तत्त्वस्य प्रकृतिः प्रधानं वा इति रूपेण नामकरणं विशेष सिद्धान्तानाम् आधारीकृत्य जातम्। अतः उभयविधः प्रयोगः यथार्थः भवति। श्रीमद्भगवद्गीतायामपि अनादि अक्षर क्षेत्र जोनि अनंत अपरिच्छिन्न अव्यक्त आदि रूपेण प्रकृत्याः प्रधानस्य वा स्वरूपं निरूपितं वर्तते। तत्र अव्यक्तादीनि भूतानि व्यक्त मध्यानि भारत अव्यक्त निधनान्येव तत्र का परिदेवना इति द्वितीयाध्यायस्य 28तमे श्लोके प्रकृत्यर्थे अव्यक्त पदं व्यवहृतं वर्तते। श्रीमद्भगवद्गीतायाम् अस्य शब्दस्य लिंगत्रयेषु प्रयोगः दृश्यते, परन्तु केवलं नपुंसकलिंग प्रयुक्तम् अव्यक्त पदं प्रकृत्यर्थवाचकं भवति। तत्र अव्यक्तोयमचिन्तोयमकार्योयमव्यक्तोयमचिन्तोयमविकार्योयमुच्यते। तस्मादेव विदित्वेन नानो शोचितमर्हसि इति द्वितीयाध्यायस्य 25तमे श्लोके। तथा अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम इति अष्टमाध्यायस्य 21तम श्लोके प्रयुक्तम् अव्यक्तपदं पुरुषस्य द्योतकं भवति। परन्तु परः तस्मात् भावोऽन्यो अव्यक्तो अव्यक्तात् सनातनः इत्यत्र अष्टम अध्यायस्य 20तमे श्लोके वारद्वयं प्रयुक्तम् अव्यक्तपदं प्रकृति पुरुष उभयार्थे उद्दिष्टं वर्तते। वस्तुतः संसारस्य विकसितावस्थायाम् एवं लिंग विभाजनं संभवति। संसार रूपेण स्वीकृतौ प्रकृति पुरुषौ प्रायशः नपुंसकलिंगे प्रयुक्तौ अस्मिन्नेव लिंगे सर्वेषां पर्यावसान संभवात्। प्राचीन आर्य ग्रंथेषु प्रकृति पुरुषौ स्त्री पुंसाभ्यां व्यतिरिक्तौ इति वर्णितम् अस्ति। श्रीमद्भगवद्गीतायां गीतायाः द्वितीयाध्यायस्य 28तमे श्लोके प्रयुक्तस्य अव्यक्तपदस्य निश्चित लिंग ज्ञानं न भवति। अतः अव्यक्तपदस्य अदर्शनम् इत्यर्थः निश्चितः। अप्रत्यक्षत्वात् पुरुषः यथा अव्यक्तः तथा कारणानामपि कारणात् इन्द्रियगोचरत्वात् प्रकृतिरपि अव्यक्ता भवति। सांख्ये कार्याणां व्यक्ताव्यक्तरूपेण अवस्थाद्वयं स्वीकृतं वर्तते। तेषां परमाव्यक्तावस्था तु प्रकृतिः। न केवलम् अव्यक्तपदस्य अर्थः प्रकृतिः अपितु अन्यान्यपि पर्यायवाचकपदानि श्रीमद्भगवद्गीतायां समुपलभ्यते। तत्र
तृतीयाध्यायस्य 28तमे श्लोके तत्त्ववित्तु महाबाहु गुण कर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते इत्यत्र तत्त्वपदं प्रकृत्यर्थे प्रयुक्तम्। तथा च प्रकृते गुण सम्मूढा इति तृतीयाध्यायस्य 19तमे श्लोके प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते इति तृतीयाध्यायस्य 27तमे श्लोके तथा प्रकृतिं जानति भूतानि निग्रह किं करिष्यति इति तृतीयाध्यायस्य 33 श्लोके व्यवहृतः प्रकृति शब्दः सांख्य स्वीकृत प्रकृतिवाचकः। गीतायां दैवी हेसा गुणमयी मम माया दुरत्यया मामेवं जे प्रपद्यन्ते मायामेतं तरन्ति ते इति सप्तमाध्यायस्य 14 श्लोके प्रयुक्त दुरत्यया इति पदेन प्रकृति एव अभिप्रेता। तत्र प्रयुक्तं मायापदमपि प्रकृतेः पर्याय रूपेण प्रयुक्तं। तत्र पंचमाध्यायस्य 14तमे श्लोके न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्म फल संयोगम अपरे न स्वभावस्तु प्रवर्तते इत्यत्र प्रकृत्यर्थे एव संयोग शब्दः प्रयुक्तः वर्तते। पुनश्च अपरेयमिति स्तन्यं प्रकृतिं विद्धि मे परं जीवभूतं महाबाहु जयेदं धार्यते जगत् इति सप्तमाध्यायस्य 5 श्लोके प्रकृति प्रयुक्तं प्रकृतिपदं विकृति व्यतिरिक्त मूल प्रकृतिरिति द्योत्यते। अव्यक्तादयः सर्वा इत्यत्र अव्यक्तं द्वितीयाध्यायस्य 28 श्लोकोक्तम् अव्यक्तपदम् अव्यक्तपदस्य अनुरूपं भवति। तत्र द्वितीयाध्यायस्य 28तमे श्लोके अव्यक्तादीनि भूतानि व्यक्त मध्यानि भारत अव्यक्त निधनन्येव तत्र का परिदेवना इत्यत्र अव्यक्तपदं वारद्वयं प्रयुक्तं वर्तते। तत्र प्रथमतः उत्पत्ते प्राक् अपरतः विनाश अनन्तरम् इति रूपेण वस्तु अव्यक्तावस्थायां तिष्ठति इति वर्णितमस्ति। एवं अन्यत्रापि अव्यक्तपदस्य कदाचित् प्रकृत्यर्थे कदाचित् पुरुषार्थे च प्रयोगः जातः। प्रकृतिं जानति प्रकृतिं स्वामवष्टम्भ्य प्रकृतेर्वशात् मयाध्यक्षेण प्रकृति श्रूयते सचराचरं मम जोनिर्महद् ब्रह्म इत्यादिष्वपि सांख्यानुसारं प्रकृति पुरुष शब्दयोः स्वरूपं स्पष्टं। तत्र प्रकृतिपदं जगदुपादानत्वेन पुरुषपदं च जगत् निमित्तत्वेन वर्णितम्। श्रीमद्भगवद्गीतायां 13 अध्याये क्षेत्रज्ञयोः विचारः प्रकृति पुरुषयोः अचेतन चेतनत्वेन तमः प्रकाशरूपेण विकारी शुद्ध रूपेण च वर्णितः। पुनश्च प्रकृतिजैः स्वभाव प्रभवैः इत्यादिषु प्रयुक्तानि प्रकृति स्वभाव पदानि सांख्य स्वीकृत प्रकृतिवाचकानि भवन्ति। एवं श्रीमद्भगवद्गीतायाम् अव्यक्तं माया ब्रह्म जोनि स्वभावादीनि पदानि प्रकृतेः पर्यायवाचक रूपेण उपलभ्यन्ते। तत्र श्रीमद्भगवद्गीतायां शाश्वत अनादि रूपेण च प्रकृति तत्त्वं चित्रितं वर्तते। तत्र प्रकृति पुरुषयोः उभयोऽपि अनादित्वं स्वीकृतं। प्रकृति सकाशात् सर्वेषां विकाराणां कार्याणां वा समुत्पत्तिर्भवति। प्रकृति एव कार्यकारणकर्तृत्वे हेतुः भवति। पुरुषः प्रकृतौ संयुक्तः सन् प्रकृतिजान् गुणान् भुङ्क्ते। गुणसंगात् जीवात्मनः सदसज्जनिधारण पूर्वकं जन्म ग्रहणं भवति। प्रकृत्या एव सर्वविध कर्म संभवति। संपूर्णस्य विश्वात्मकस्य जगतः उपादान कारणं प्रकृति एव भवति। सर्वेषामपि व्यक्तपदार्थानाम् उत्पत्ति कारणमेव प्रकृतिः। तत्र सर्वकर्तृरूपेण परमेश्वरस्य शक्तिरूपेण च द्विधा प्रकृतिपदस्य प्रयोगः समुपलभ्यते। डॉक्टर एस.एन. दासगुप्त महोदयेन संभवतः ईश्वरस्य शक्तिरूपेण प्रकृतिपदस्य प्रयोगः कृतः। तत्र प्रकृतितत्त्वरूपेण प्रयोगः तु कालान्तरे अभूत् इति तस्य मतम्। प्रकृतिवशात् पुरुषः स्वं कर्तारूपेण स्वीकरोति इति
तृतीयाध्यायस्य 27तमे श्लोके वर्णितमस्ति। तथा च संसारेऽस्मिन् प्रकृत्या एव अज्ञानेन आवृत्ताः सन्तः प्राणिनः मोहग्रस्ताः भवन्ति इति प्रतिपादितं वर्तते। तत्र तथा च श्लोकद्वयं भवति प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विगुणात्मा कर्ताहमिति मन्यते इति। पुनश्च नादत्ते कस्यचित् पापं न चैवं शुक्लं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः इति च। प्रलय काले प्रकृतौ एव सर्वे लीना भवन्ति। सर्वविधं कर्म प्रकृत्या एव सम्भवति। कर्मफलानां भुक्ता अपि सा एव प्रकृतिः। परन्तु अभिमानवशात् पुरुषः स्वं कर्ता इति आमनति। अत्यन्तं शक्तियुक्ता इयं प्रकृतिः, न तत्र कस्यापि नियन्त्रणमस्ति। सर्वे प्राणिनः प्रकृतिवशादेव क्रियाशीलाः भवन्ति। एवं तस्या शक्तिमत्ता विषये परिचयः मिलति। तथा च श्लोकः तृतीयाध्यायस्य 33तमः श्लोकः सदृशं चेष्टते स्वस्य प्रकृतिर्ज्ञानवानपि प्रकृतिं जानति भूतानि निग्रहः किं करिष्यति इति। सापि सम्पूर्ण संसारस्य धारयित्री। तत्र उक्तमस्ति चतुर्थाध्यायस्य 17तमः श्लोकः तथा कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः इत्यत्र कर्म अकर्म विकर्म रूपेण सांख्योक्त सत्वरजस्तमसां साम्यावस्था रूपायाः प्रकृते स्वरूपं स्पष्टं परिलक्ष्यते। सृष्टि काले अव्यक्त प्रकृति सकाशात् विकसितं भवति इदं जगत्। एवं च प्रलय काले इदं व्यक्तं जगत् स्वमूल कारणे प्रकृतौ व्युत्क्रमेण लीनतां गच्छति। सांख्य वर्णित सृष्टि विकास विषयस्य श्रीमद्भगवद्गीतायां सर्वस्य आविर्भाव तिरुभाव विषयक वर्णनेन साकं पर्याप्त रूपेण साम्यम् अस्ति इति प्रतीयते। श्रीमद्भगवद्गीतायां सर्गकालस्य दिवसत्वेन प्रलयकालस्य च रात्रिरूपेण वर्णनं समुपलभ्यते। तथा च अष्टमाध्यायस्य 18तमः श्लोकः यथा अव्यक्तात् व्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्त संज्ञके। पुनश्च अष्टमाध्यायस्य 19तमः श्लोकः तथा रात्र्यागमे अवसः पार्थ प्रभवत्यहरागमे। पुनश्च एवं श्रीमद्भगवद्गीतायामपि अष्टौ प्रकृतयः सांख्यशास्त्र सम्मतः। तत्र मूल प्रकृति अभिकृतिः महदद्य सप्त प्रकृति विकृतयः नाम महत्तत्वम् अहंकारः पंच तन्मात्राणि एतेषां प्रकृति विकृति रूपेण ग्रहणम्। तत्र मूल प्रकृति एका तथा बुद्धि अहंकार पंच तन्मात्र भेदेन सप्त प्रकृति विकृतयः एवं आकल्य अष्टौ प्रकृतयः भवन्ति सांख्यमतानुसारम्। श्रीमद्भगवद्गीतायामपि अष्टौ प्रकृतयः उल्लिखिताः सन्ति। तथा च भूमिरापो अनलो वायुः मनो बुद्धिरेव च अहंकार इति मे भिन्ना प्रकृति अष्टधा इति 7माध्यायस्य 4th श्लोकः। तथा च यथा भूमि जल अग्नि वायु आकाश मन बुद्धि अहंकारश्चेति। तत्र मन इति पदस्य मूल प्रकृति रूपेण प्रयोगः वर्तते। सांख्ये पुरुषत् अतिरिक्त तत्व रूपेण मूल प्रकृत्या सह 24 तत्वानां ग्रहणं दृश्यते। मूल प्रकृत्या सह अन्येषां 23 तत्वानां ग्रहणम् इति आकल्य 24 तत्वानि जड़ तत्वानि भवन्ति। तानि च तत्वानि यथा मूल प्रकृति अभिकृतिः महदद्या सप्त प्रकृति विकृतयः षोडशकस्तु विकाराः न प्रकृति न विकृति पुरुष इति सांख्यकारिकायाम् उल्लेखोऽस्ति। तथा अर्थात् मूल प्रकृतिः पुनश्च बुद्धिः नाम महत्तत्वम् अहंकारः पंच तन्मात्राणि एकादश इन्द्रियाणि पंच महाभूतानि चेति। सांख्ये परिगणितानाम् एतेषां तत्त्वानां समुल्लेखः श्रीमद्भगवद्गीतायामपि दृश्यते। तथा श्रीमद्भगवद्गीतायाः 13अध्यायस्य 5मः श्लोकः यथा महाभूतान्यहंकारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च
पंचचेन्द्रिय गोचरः इति एवं च एतेषां तत्त्वानां अपरक्रमेण अन्यत्र वर्णनं समुपलभ्यते तथा तृतीयाध्यायस्य 243तम श्लोक तथा इंद्रियाणि परन्यायोः इंद्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्जो बुद्धि परसस्तु सः इति एवं रूपेण देवी भागवते अपि अष्ट प्रकृत्या सह 16 विकाराः वर्णिताः सन्ति। भागवते अपि तत्त्वसमाप्त सूत्र चतुष्टयानां समुल्लेखः उपलभ्यते। अनन्तरं बुद्धितत्त्वं श्रीमद्भगवद्गीतायां बुद्धितत्त्वं नाम महत्तत्त्वं श्रीमद्भगवद्गीतायां सामान्य बुद्धि समस्त बुद्धि ज्ञानादि अर्थेषु बुद्धि शब्दस्य प्रयोगः दृश्यते। तथा एषा ते भीता सांख्ये बुद्धिर्योगेत्तिमां शृणु इत्यत्र बुद्धि शब्दः प्रकृति पुरुष विषयक ज्ञानार्थे बुद्ध्या युक्तो यथा पार्थ कर्म बन्धं प्रहास्यसि इत्यत्र सांख्य ज्ञानार्थे च प्रयुक्तः। एवं बुद्धौ शरणमिच्छस्व इत्यत्रापि बुद्धि शब्दः सांख्य बुद्धि प्रत्यायकः द्वितीयाध्यायस्य 49तम श्लोकः। तत्र व्यवसायात्मिका बुद्धि एकः कुरुनन्दनः इति द्वितीयाध्यायस्य 41तम श्लोकः। पुनश्च व्यवसायात्मिका बुद्धि समाधौ न विधीयते इति द्वितीयाध्यायस्य 44तम श्लोकः। इत्यादिषु बुद्धि शब्दः अंतःकरणस्य निश्चयात्मिकाया वृत्तेः परिज्ञापकः भवति। एवं नास्ति बुद्धिरयुक्तस्य न च युक्तस्य भावना न च भावयत शान्तिः असन्तस्य कुतः सुखम् इति द्वितीयाध्यायस्य 66तम श्लोके। तथा च बुद्धि पर्यवतिष्ठते इति तत्र द्वितीयाध्यायस्य 65तम श्लोकादिषु निश्चयगामिनी अर्थे अयं शब्दः प्रयुक्तः वर्तते। तत्र तं बुद्धि संयोगं लभते पौर्वदैहिकम् इति षष्ठाध्यायस्य 43तम श्लोके अयं पूर्वजन्म प्राप्त बुद्ध्यर्थबोधकः वर्तते बुद्धि शब्दः। पुनश्च द्वितीयाध्यायस्य 57तम श्लोके नाभिनन्दति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता इत्यत्र प्रज्ञा द्वारा विवेकजन्य बुद्धि निरूपणं जातम्। एवं च बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्विनामहम् इति सप्तमाध्यायस्य 10 श्लोके कर्तव्योः विभेदिका बुद्ध्यर्थे तदस्य हरति प्रज्ञां वायुर्नाभमिवाम्भसि इति द्वितीयाध्यायस्य 67तम श्लोके प्रज्ञायाः तात्पर्यम् आत्मा अनात्म विषयक विवेक ज्ञानजन्य बुद्धि इति। पुनश्च अष्टादशतम अध्यायस्य 30, 31, 32तम श्लोकेषु सात्विकी राजसी तामसी भेदेन त्रिविधा बुद्धिः वर्णिता वर्तते। गीतायां स्मृति बुद्धियो भिन्नार्थे प्रयोगः समुपलभ्यते। तथा तत्र द्वितीयाध्यायस्य 63तम श्लोक तथा ध्यायतो विषयान् पुंसः संगस्तेषु पदायते संगात् संजायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृति विभ्रमः स्मृति भंसात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति इति इंद्रियापेक्षया श्रेष्ठं मनः तस्मादपि श्रेष्ठा प्रज्ञा अतः प्रज्ञा शब्दः बुद्ध्यर्थे प्रयुक्तः। इंद्रिय प्रज्ञायाः प्रयोगे अपि प्रज्ञा शब्दः बुद्ध्यर्थकः भवति। मनोबुद्ध्योः इंद्रियेषु अंतर्भावः इंद्रियाणि मनोबुद्धिरिति प्रयोगः अस्य प्रतिपादकः। तत्र इंद्रियं मनः बुद्धिश्च इति क्रमशः पर इत्युक्तः। पुनश्च बुद्धिः धृतिः इति उभयोः भिन्नार्थे प्रयोगः तत्र दृश्यते। श्रीमद्भगवद्गीतायां द्वितीयाध्यायस्य 65तमे श्लोके एकादशाध्यायस्य 24तमे श्लोके अष्टादशाध्यायस्य 50तम श्लोकादिषु पुनश्च श्रीमद्भगवद्गीतायां
बुद्धि मनसो एकस्मिन्नेव अर्थे प्रयोग अपि न एकस्मिन्नेव अर्थे प्रयोगः अपि न दृश्यते तथा तत्र वर्णितमस्ति दशमाध्यायस्य 44तमः श्लोकः। सात्विकादि भेदेन त्रिविधया बुद्धे तथा अनुरूपं त्रिविधं फलमपि सम्भवति इति वर्णितमस्ति श्रीमद्भगवद्गीतायाम् अष्टादशाध्यायस्य 30 श्लोकादारभ्य 33तम श्लोके तथा च अष्टादशाध्यायस्य 20 श्लोकात् 22 श्लोके च। गीतायां मन षष्ठानीन्द्रियाणि प्रकृतिस्थानि गच्छति इति 15 7 श्लोके मनसः षष्ठतम स्थानानन्तरं सप्तम स्थान रूपेण बुद्धे परिगणनं संभवति इति वर्णितमस्ति। तत्र द्वितीयाध्यायस्य 44तमे श्लोके इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते इति वर्णनं वर्तते। अत्र इन्द्रियाणि परन्याहो इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धि जो बुद्धे परतस्तु च इति तृतीयाध्यायस्य 244तमः श्लोकः। इत्यत्र अपि मनसः अनन्तरं बुद्धे सप्तम स्थानं गृहीतं वर्तते। एवं नारदपुराणे दशमेन्द्रियत्वेन बुद्धे ग्रहणं दृश्यते। श्रीमद्भगवद्गीतायां शरीरं नवद्वारपूर्वम् इति वर्णितमस्ति। तत्र श्रीमद्भगवद्गीतायाः पंचमाध्यायस्य 13तमे श्लोके एवं वर्णितम् अस्ति। अतः संपूर्ण शरीरावृत्त त्वगिन्द्रियस्य दशमेन्द्रियत्वेन ग्रहणं ज्ञान कर्म रूप दश संख्यकैः इन्द्रियैः सह एकादश इन्द्रियत्वेन मनसः ग्रहणं यत्र बुद्धे स्थानं 12 भवति। श्रीमद्भगवद्गीतायां मनसः प्राणेन्द्रियत्वेन अपि प्रयोगः दृश्यते। श्रीमद्भागवते अपि बुद्धिन्द्रिय मनः प्राणान् इत्युल्लेखः वर्तते। एतेन इन्द्रियैः सह प्राणानां निबिडः सम्बन्धः सिद्धः। योगक्रियायां प्राणनिरोधः इन्द्रिय निरोधस्य प्रथम सोपानं भवति। श्रीमद्भगवद्गीतायां बुद्धि अहंकारः मनः तथा दश संख्यकाणां इन्द्रियाणां निरूपणमपि वर्णितमस्ति। तत्र इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरा इति रूपेण 13 5 श्लोके उल्लेखः वर्तते। बुद्धिस्तु व्यवसायात्मिका इति श्लोकवार्तिके स्पष्टं। तत्र अयं भावः श्रीमद्भगवद्गीतायामपि स्पष्टः। तथा द्वितीयाध्यायस्य 44तमः श्लोकः भोगैश्वर्य प्रसक्तानां त्वया पहुतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते इत्यत्र। भूतेन्द्रियाणामपि उपादानत्वेन अहंकारस्य ग्रहणं सांख्यशास्त्र सम्मतं भवति। तत्र बुद्धेः सत्त्व समुद्रेकात् समुत्पन्नत्वात् अहंकारः सात्विकः भवति। बुद्धिवत् अहंकारः अपि सात्विक राजस तामस इति भेदेन भेदत्रयेन विभक्तः भवति। ज्ञानं तत्र ज्ञान कर्मेन्द्रियोः विभागः सर्वत्र मान्यः। सूक्ष्म शरीरस्य प्रमुख घटकत्वेन एकादश इन्द्रियाणां ग्रहणं युक्तं भवति। सूक्ष्म शरीरस्य अवयवाः समानरूपेण सर्वत्र स्वीकृताः सन्ति। श्रीमद्भगवद्गीतायाम् एकत्र ज्ञानेन्द्रियेण साकं षष्ठ इन्द्रियत्वेन मनसः ग्रहणं समुपलब्धम्। तत्र कर्मेन्द्रियाणि संयम्य च आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते इति तृतीयाध्यायस्य 6तमे श्लोके मनसा सह कर्मेन्द्रियाणां प्रयोगः स्पष्टः। तत्र क्षेत्रस्य वर्णना प्रसंगे मनसः एकादशेन्द्रियेषु ग्रहणं दृश्यते। यथा 13 5 श्लोकः तथा महाभूतान्यहंकारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचरा इति। इन्द्रियाणां परिगणन प्रसंगे सामान्यतः एकादश इन्द्रिय रूपेण मनसः ग्रहणं जातम्। षोडश विकारेषु एतेषाम् एकादश इन्द्रियाणाम् अन्तर्भावः भवति। विषयाणां प्रत्यक्षीकरणे पंच ज्ञानेन्द्रियाणां ग्रहणं भवति। मनस्सहायतया बुद्धे अभिप्रायस्य कार्यरूपेण परिणमनं कर्मेन्द्रियाणां
कार्यम सांख्य सम्मत पंच तन्मात्राणामपि स्पष्ट संकेतः श्रीमद् भगवद्गीतायां समुपलब्ध। तत्र पंच तन्मात्राणि यथा तत्र शब्द स्पर्श रूप रस गंधाख्यानि पंच तन्मात्राणि सांख्य सम्मतानि भवन्ति। तत्र श्रीमद् भगवद्गीतायामपि सप्तमाध्यायस्य अष्टम नवम श्लोके तत् एवं पंचतन्मात्राणां वर्णनं जातं यथा रसोहम अप्सुकौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दखे पौरुषं नुषु तथा च पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसु जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। एवं श्लोकद्वयोः मध्ये तत्र सांख्योक्त पंचतन्मात्राणां वर्णनं समुपलभ्यते। एवं सांख्य शास्त्र स्वीकृत पंच महाभूतानामपि वर्णनं श्रीमद् भगवद्गीतायां बहुत्र समुपलभ्यते। तथा च त्रयोदश अध्यायस्य पंचम श्लोकः महाभूतान्यहंकारः इत्येवं रूपेण पुनश्च सप्तम अध्यायस्य चतुर्थ श्लोकः तथा भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यन्मे भिन्ना प्रकृतिरष्टधा इत्यत्र सांख्योक्त पंच महाभूतानामपि वर्णनं समुपलभ्यते। एवं रूपेण दिक्कालयोः पृथक् अस्तित्वं सांख्य शास्त्रस्य नैव मान्यं भवति। तत्र जातस्य हि ध्रुवमृत्यु ध्रुवं जन्म मृतस्य च इति सांख्योक्त द्वितीयाध्यायस्य सप्तविंशतमे श्लोके कालचक्रेण सर्वे परिभ्रमन्ति इति वर्णितमस्ति। अतः सांख्ये कालः कार्यस्य अवस्थारूपेण वर्णितः वर्तते। सीमित असीमित रूपेण दिक्कालयोः द्विविधं रूपं तत्र निरूपितमस्ति। सीमितत्वात् आकाशेन साकं दिशा सम्बन्धः वर्तते। नित्यत्वाच्च प्रकृतिः एव तस्य पर्यवसानं भवति। दिशः क्षुद्रतमो भागः भवति अणुः। कालस्य क्षुद्रतमो भागः भवति क्षणः। परिवर्तनस्य प्रत्येकम् एकत्वं क्षण इत्युच्यते। क्षणानाम् एकीकरणेन दण्डादि प्रत्ययानां समुत्पत्तिर्भवति। एवं एकीकरणं तु बुद्धेः कार्यं भवति। अतः कालः बुद्धेः कार्यम् इति योगदर्शने अपि स्वीकृतं वर्तते। एतेन कालस्य पृथक्तत्वरूपेण सांख्ये नैव परिगणनम् इति अन्ततो गत्वा एवं तत्र कथयितुं शक्यते यत् सांख्यशास्त्रं द्वितत्व प्रतिपादकं दर्शनम्। अत्र जडतत्वं भवति प्रकृतिः चेतनतत्वं च पुरुष इति। एवं उभयमपि प्रकृतिपुरुषौ परस्परं प्रतीपस्वभावौ प्रकृतिपुरुषयोः अनादितत्वरूपेण ग्रहणं सांख्यशास्त्रसम्मतं। सांख्यमते यथा प्रकृति अनादि तथा पुरुषोऽपि यथा प्रकृति नित्यः तत्र तथा पुरुषोऽपि नित्यः। एतयोः परस्पर सहकारेण जगत् रचनं सम्भवति। तत्र पुरुष प्रकृतिस्थः सन् जगत् सर्जना भवति इति वर्णनं सांख्यशास्त्रे समुपलभ्यते। जगत् रचनार्थं प्रकृति उपादान कारणं भवति, पुरुषः च निमित्त कारणं भवति। एवं रूपेण सांख्यमते प्रकृति भवति सत्व रजस्तमो रूपाणां गुणत्रयाणां साम्यावस्था। साम्यावस्था प्रकृति गुणत्रयाणां साम्यावस्था भवति प्रकृति। एतेन वैषम्यावस्था विकृतिरुति उच्यते। यदा सत्व रजस्तम रूपाणां गुणत्रयाणां क्षोभः जायते प्रकृति संयोगात् तदा महत्तत्व अहंकार एकादश इंद्रिय पंच तन्मात्र पंच महाभूत रूपाणां त्रयोविंशति विकृति तत्वानां समुत्पत्तिर्जायते। अतः प्रकृतेन क्रियते जया सा प्रकृतिः इति व्युत्पत्त्यनुसारं प्रकृतिः महदादि त्रयोविंशति तत्वानां उत्पादिका भवति। अतः प्रकृति अन्यथा भवति। प्रकृतेन धीयते अंतर्लीयते सर्वं जगत् तस्मिन् इति अनुसारं समग्रमपि जगत् समग्रस्यापि जगतः प्रकृतौ एव अन्तर्भावः। अतः प्रधानमपि
तस्या प्रकृतेः नामान्तरं भवति। तत्र अकार्यावस्था उपलक्षितं गुणसामान्यं प्रकृति इति सांख्य प्रवचन भाष्ये विज्ञानभिक्कुणा वर्णितं। नाम सत्त्वरजस्तम गुणानां त्रयाणां गुणानां साम्यावस्था प्रकृति उच्यते। तदानीं न कस्यापि कार्यस्य समुत्पत्तिर्भवति इति अकार्यावस्था इत्युच्यते। अकार्यावस्था उपलक्षितं तत् गुणसामान्यं नाम सत्त्वरजतम गुणानां त्रयाणां साम्यावस्था सा एव अवस्था प्रकृति इति उच्यते। अतः प्रधानमपि तस्य नामान्तरं भवति। अनादि अक्षर नित्य सर्वबीज सूक्ष्म अव्यक्त अपरिच्छिन्न अलिंग इत्यादि रूपेण त्रिगुणात्मिकायाः प्रकृतेः वर्णनं श्रीमद्भगवद्गीतानुमोदित सांख्य शास्त्रे दृश्यते। संक्षिप्त सृष्टि प्रलय विषयः श्रीमद्भगवद्गीतायामपि दिवरात्रि रूपेण वर्णितः। सांख्य शास्त्रोक्त अष्टौ प्रकृतयः इति शब्दस्य उल्लेखः भिन्न भिन्न रूपेण श्रीमद्भगवद्गीतायां समुपलभ्यते। संक्षिप्त पंचविंश तत्त्वानां पर अपरक्रमेण वर्णनं श्रीमद्भगवद्गीतायां जातं। तत्र पंचविंश तत्त्वानां पर अपरक्रमेण नाम कार्यं भवति परतत्त्वं कारणं भवति अपरतत्त्वं। नाम पंच महाभूतानां उत्पत्ति पंच तन्मात्र सकाशात् भवति इति कृत्वा पंच तन्मात्रापेक्षया पंच महाभूतानि पराणि भवन्ति। पंच तन्मात्राणां कार्यं पंच महाभूतानां कार्यं पंच तन्मात्रम् अतः पंच तन्मात्राणां पंच महाभूत अपेक्षया परत्वेन ग्रहणम्। एवं रूपेण पंच तन्मात्राणां एकादश इन्द्रियाणाम् इति 16 पदार्थानां उत्पत्तिः अहंकार सकाशात् भवति इति कृत्वा अहंकार भवति परः। एवं च अपरत्वेन अपरतत्त्वेन पंच तन्मात्राणां एकादश इन्द्रियाणां च ग्रहणम्। तथैव महत्तत्व सकाशात् अहंकारस्य उत्पत्ति इति कृत्वा अहंकार भवति अपर महत्तत्वं भवति पर। तथा महत्तत्वस्यापि नाम बुद्धेः अपि प्रकृति सकाशात् उत्पत्तिर्भवति इति कृत्वा बुद्ध्यपेक्षया प्रकृति परा प्रकृति अपेक्षया बुद्धि अपरा। एवं रूपेण परिगणनं सांख्यशास्त्रे जातं। तथैव श्रीमद्भगवद्गीतायामपि उल्लेखः वर्तते। संक्षिप्त पंचविंश तत्त्वानां पर अपरक्रमेण वर्णनं श्रीमद्भगवद्गीतायामपि जातं। सामान्य समत्व ज्ञानादि अर्थेषु संक्षिप्त बुद्धि शब्दस्य प्रयोगः श्रीमद्भगवद्गीतायामपि प्रयुक्तः वर्तते। एवं च नवद्वारपुरे देहि एवं रूपेण नवद्वारपुरे शरीरे त्वगिन्द्रियस्य दशमेन्द्रियत्वेन मनसः एकादश इन्द्रियत्वेन बुद्धेः च द्वादश इन्द्रियत्वेन ग्रहणं श्रीमद्भगवद्गीतायामपि समुपलभ्यते। तथा च ज्ञान कर्म भेदेन इन्द्रियाणां विभागः उभयत्र स्वीकृतः वर्तते यथा सांख्यशास्त्रे वर्तते एवं तथैव श्रीमद्भगवद्गीतायामपि स्वीकृतः अस्ति। सांख्यसम्मत पंच तन्मात्राणां पंच महाभूतानां च स्पष्टतः समुल्लेखः श्रीमद्भगवद्गीतायामपि जातः। एवं रूपेण संक्षिप्त जड़तत्त्वानां अविकल रूपेण प्रायशः ग्रहणं श्रीमद्भगवद्गीतायां ग्रहणं वर्णनं वा श्रीमद्भगवद्गीतायामपि स्पष्टं दृश्यते इत्येव उक्त्वा अद्य विरमामि विस्तरात्। मम गुरवः सन्ति प्रोफेसर प्यारिमन पट्टनायक महोदयाः सभापतिरूपेण अत्र विराजन्ते। तेषां चरणकमलेषु भूयो भूयः नमस्करोमि। एवं च मम वचनम् अत्रैव उपसंहरामि। सर्वेभ्यो नमो नमः। धन्यवादाः गुरवः। सृष्टौ कार्यकारणभावेनापि मूलकारणतया प्रकृतेः सिद्धिर्भवति। जगतः नानात्वे तत्कारणभूते अव्यक्ते च तादात्म्येनापि प्रकृतिर्सिद्धिः जायते। श्री गीतायाम् उच्यते प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते। पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते इति। श्री गीतायां सांख्योक्त
जड़तत्व स्वरूप विषय विशेष व्याख्यानं भवन्तः उपस्थाप्य अस्मान् आह्लादितवन्तः अस्माकं ज्ञानवृद्धेः हेतुः अभवन्। वयं धन्याः कृतकृत्याः अनुगृहीताश्च। स्वामी विवेकानंद लोक संसद परिवार पक्षतः सभक्तिकं प्रणाम पुरस्सरं सकृतज्ञतां ज्ञापयामि, नमस्करोमि। नमो नमः। अधुना अध्यक्ष भाषणं भविष्यति। अध्यक्ष भाषणं ये महाभागाः प्रदास्यन्ति ते महाभागानां परिचयस्य आवश्यकता नास्ति। ते महाभागाः अस्माकं सर्वेषां परिचिताः। अस्य कार्यक्रमस्य आधारपुरुषाः प्राच्य पाश्चात्य दर्शनादि शास्त्र कुतुभरि परिश्रमाः विद्वांसः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य सर्वदर्शन विभागस्य अध्यक्षचराः गुरवः श्रीमन्तः प्रोफेसर प्यारिमोहन पट्टनायक महाभागाः मया सश्रद्धं प्रणमाञ्जलि पुरस्सरं विनिवेद्यन्ते। कृपया अध्यक्ष भाषणम् उपस्थापयन्तु इति। मान्याः गुरवः। गुरवः हरि ओम्। हलो हरि ओम्। श्रूयते वा? गुरवः नमो नमः। श्रूयते गुरवः। अद्य फोन् माध्यमेन कथयामि। इतः पूर्वं कम्प्यूटर् माध्यमेन उक्तवान् आसम्। तत्र सर्वं श्रूयते मया यदुक्तं? श्रूयते। श्रूयते भूयते। ॐ श्री परमात्मने नमः। कृष्णं वन्दे जगद्गुरुं सर्वेभ्यः विचारसत्पाशुभ्यः नमो नमः। भवन्तः सर्वे जानन्ति गीता शास्त्रस्य अध्ययनं वर्षावधि अस्माभिः क्रियते। तत्र अस्माकं महत् सौभाग्यम् इदानीं समग्र गीतायाः अध्ययनम् अस्माभिः कृतम्। इदानीं विशेषालोचना क्रियते। अद्य श्रीमता प्रलयकुमारानन्द महोदयेन गीतायां कथं सांख्यतत्त्वानि वर्णितानि सन्ति तत् विस्तृतरूपेण कथितवन्तः। विषयः अद्य वर्तते भगवद्गीतायां सांख्यतत्त्वस्वरूपमिति। भवन्तः जानन्ति सांख्यशास्त्रम् इदानीं यद् उपलभ्यते तत्तु निरीश्वरसाङ्ख्यमिति दार्शनिकानां सिद्धान्तः। शेश्वरसाङ्ख्यस्य वर्णनं श्रीमद्भागवते वर्तते। पुनश्च भगवद्गीता यथा उपनिषदां सारः तथा श्रीमद्भागवतं ब्रह्मसूत्राणां सारः इति पंडितैः विद्वद्भिः प्रतिपाद्यते। इदानीं यद् उक्तं प्रवाचकेन तत्र समग्र सांख्यशास्त्रस्य विवरणं कथं गीतायां वर्तते तदुक्तं। भेदः वर्तते यत् निरीश्वरसाङ्ख्यवादिनां निरीश्वरसाङ्ख्ये प्रकृतेः प्राधान्यं वर्तते। प्रकृति जड़ा भवति, प्रकृति कर्त्री भवति, पुरुषस्तु उदासीनगतव्यथः इति उच्यते। पुरुषः प्रकृते अधीन इव
तत्र उपदिष्टः। प्रकृतेः प्राधान्यं वर्तते, पुरुषस्य तथा प्राधान्यं नास्ति। पुरुषः नित्यमुक्तः शुद्धः, केवलं प्रकृत्याः वशात् आत्मानं मूढ इव मन्यते, अशुद्ध इव मन्यते, अमुक्त इव मन्यते इति सिद्धान्तः वर्तते। तत्र ईश्वरविषये आलोचना नास्ति, परन्तु शेश्वर सांख्ये तथा प्रवाचकेन उक्तम् अव्यक्तपदस्य प्रयोगः प्रकृतेः कृते वर्तते, पुरुषस्यापि कृते वर्तते। अत्र श्रीमद्भगवद्गीतायां ये श्लोकाः सन्ति तत्र कुत्रापि जडशब्दस्य प्रयोगः नास्ति। यद्यपि जडत्वं मोहग्रस्ते अस्माभिः दृश्यते, चैतन्यस्य यत्र उल्लेखः सम्यक्तया न कर्तुं शक्यते तत्रैव जडता आयाति। जडपदस्य प्रयोगः कुत्रापि भगवद्गीतायां नास्ति, परन्तु तस्य स्थाने मूढः, मूढतायामेव जडता वर्तते। मोहग्रस्तः जीवः जड इव भवति। तथैव भगवतः श्रीकृष्णस्य, भगवतः परमात्मनः, परब्रह्मणः या मायाशक्ति वर्तते, अघटनघटनपटीयसी माया, सा माया एव जगत् रचने सहायिका भवति। परन्तु सांख्यदर्शने प्रकृति न ईश्वराधीना, स्वयमेव कर्त्री भवति, स्वयमेव जगन्निर्माति, स्वयमेव ज्ञानेन पुरुषं मोचयति, अन्यैः अज्ञानादिभिः पुरुषं बन्धयति। एवं प्रकारेण दर्शनं यद् वर्णितं वर्तते श्रीमद्भगवद्गीतायां, तत्र इदं किमपि वस्तु जातं नास्ति यत् भगवान् न भवति, परब्रह्म न भवति। सर्वं चेतनात्मकं, जडं किमपि नास्ति। केवलं विस्मृतिवशात्, यद्यपि भगवता वर्णितं वर्तते गीतायां भिन्ना प्रकृतिरष्टधा, तत्र सांख्योक्त अव्यक्तादीनां संक्षिप्त पंचमहाभूतानां मनः बुद्धि अहंकाराणां वर्णनं वर्तते। परन्तु एतत् सर्वं ब्रह्मात्मकं चित्तप्रज्ञः च भवति, स सर्वत्र ब्रह्मदर्शनं करोति। भूमिरापो नलो वायु खं मनः बुद्धिरेव च अहंकार इति मे भिन्ना प्रकृतिरस्तथा। यथा भगवान् जगन्निर्माति, तत्र स्वमायया स्वशक्त्या एव जगन्निर्माणं करोति। तत्र सशक्ति द्वयं, तत्र एका प्रकृति रूपा शक्ति, तत्र भूमिरापो नलो वायुरूपेण, अपरा प्रकृति उच्यते। पुनश्च परा प्रकृति रूपं तु भवति जीवभूत महाबाहो जयितं धार्यते जगत्। तव भगवान् स्वयमेव जीवरूपेण आत्मानं प्रकाशयति, सा परा प्रकृति भवति जगतः। पुनः त्रिगुणात्मिका माया रूपेण अपरा प्रकृति भवति। एवं भगवतः सकाशात् न जीवस्य भेदः वर्तते, न प्रकृत्याः भेदः अस्ति। स्वयमेव जगन्निर्मातुं
लीलां विरचयितुं स्वयमेव प्रकृतिरूपेण स्वयमेव पुरुषरूपेण आविर्भवति। भक्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। अतएव रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। एवं प्रकारेण परब्रह्म परमात्मा एव सर्वत्र तद्रूपेण वर्तते। त्रिभिः गुणमयी भावैः एभिः सर्वमिदं जगत् मोहितं न अभिजानाति माम् एभ्यः परमव्ययम्। अर्थात् जहाँ मोहग्रस्त भवति तत्र त्रिगुणैः नाम त्रिभिः गुणमयी भावैः स मोहयुक्तः मूढः भवति तदानीं स परब्रह्म परमात्मानं स्वरूपं सम्यक्तया ज्ञातुं नार्हति। दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ते प्रपद्यन्ते मायामेतां तरन्ति ते। अर्थात मायया आवृतं ज्ञानं यदा माया अपसरति ब्रह्मज्ञानेन परब्रह्म परमात्मनः स्वरूपज्ञानेन तदानीं ते मायामेतां तरन्ति। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायया पुरता ज्ञान आसुरभावमाश्रिता। अत्र मूढपदस्य प्रयोगः दृश्यते। मूढः जः स एव जडतां प्राप्नोति, स एव जडः। अतएव जः ब्रह्म परमात्मनः अंशभूतः जीवः स ज्ञानेन आवृतः जडः मूढवत् तिष्ठति। तदानीं स्वस्वरूपज्ञानाभावात् नाहं प्रकाश सर्वस्य इति तत्रापि योगमाया समावृत मूढोऽयं नाभिजानाति लोकमाम् अजमव्ययम्। अवजानन्ति मां मूढा। तत्र मूढ शब्दस्य प्रयोग 9वें अध्याये मानुषी तनुमाश्रितं परं भावम् अजानन्तो मम भूतमहेश्वरम् अहमेव सर्वत्र सर्वरूपेण विराजमानोऽस्मि मम ज्ञानं तस्य नास्ति। एवं प्रकारेण त्रयोदशाध्याये महाभूतान्यहंकार बुद्धि अव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः तत्र सांख्ये तेषां वर्णनं वर्तते तत्रापि तेषां वर्तते। परन्तु भेदः अयं प्रकृति ईश्वराधीना। प्रकृति माया रूपेण यद्यपि वर्तते स ईश्वरः मायाधीशः जीवः मायाधीनः। अतएव मायाधीनेन जीवेन परब्रह्मणः सर्वत्र विराजमानत्वं न अनुभूयते तदानीं स मूढ इव जड इव तिष्ठति। एवं प्रकारेण मूढग्राहेण आत्मना यत् पीडया क्रियते तपः मोहयुक्तः स बहु कष्टं स्वीकृत्य परब्रह्मस्वरूपं ज्ञातुं चेष्टते। एवं प्रकारेण प्रकृति पुरुषस्य शक्ति भवति जीवात्मा अपि पुरुषस्य शक्ति भवति। एवं प्रकारेण तस्य परब्रह्म संदर्शनं यदा न भवति प्रकृत्यपेक्षया आवृतः सन् मूढ इव तिष्ठति जड इव तिष्ठति। एवं प्रकारेण जडतत्त्वविषये किमपि मया संक्षेपेण उक्तं बहु वक्तव्यं नास्ति यतोहि बहु किमपि प्रवक्ता उक्तं तत् तेषां स्वरूपज्ञानम् अस्माभिः कर्तुं यत्नः क्रियते चेत् अस्माकं ज्ञानं स्यात् भगवत्प्राप्तिः स्यात्। एतावत् उक्त्वा विरमामि। तत्र समयः सञ्जातः इति कृत्वा धन्योऽस्मि। धन्यवादाः गुरवः। भवन्तः स्वल्पसमयेन सांख्योक्तजडतत्त्वानां स्वरूपं यथार्थतया उपस्थापितवन्तः। अध्यक्षभाषणं प्रदत्तवन्तः। वयं धन्याः कृतकृत्याः अनुगृहीताश्च। स्वामी विवेकानंद लोक संसद पक्षतः सभक्तिकं प्रणमाञ्जलिपुरःसरं सकृतज्ञतां ज्ञापयामि नमस्करोमि। नमो नमः। अधुना धन्यवादार्पणं भविष्यति। धन्यवादार्पणं ये महाभागाः प्रदास्यन्ते ते तु अस्माकं सर्वेषां परिचिताः
महान्तः विद्वांसः रामचरितमानसादिग्रन्थे कृतभरि परिश्रमाः श्रीमन्तः कैलासचन्द्रनन्दमहाभागाः मया अनुरुध्यन्ते। कृपया अतिथीनां कृते धन्यवादार्पणं कुर्वन्तु इति मन्याः श्रीमन्तः नन्दमहाभागाः। तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। अत्र उपस्थितेभ्यः सर्वेभ्यः गुरुभ्यः सज्जनेभ्यः गीतारसपिपासुभ्यः नमो नमः। समयस्तु जातः केवलं औपचारिकदृष्ट्या एवं च शीघ्रमेव मया धन्यवादार्पणीयं वर्तते। अद्य तु महान् विषयः आसीत्। अस्माकं गुरुवर्याः श्रीमन्त आचार्याः प्रलयकुमार नन्दमहाभागाः ये विषयाः यः विषय अत्र स्थापितः ये च तत्र बिन्दवः आसन्, ये विषया मध्ये आसन्, अस्माकं कृते एवं भवति। गुरूणां ज्ञानं बहु वर्तते। एवं च गुरवः प्रायशः बहूनि उदाहरणानि भगवद्गीतातः अन्येभ्यः पुस्तकेभ्यः दत्तानि। अस्माकं कुत्रचित् बोधः भवति यतो हि वयम् अज्ञाः, कुत्रचित् बोधः न भवति, किन्तु गुरूणां प्रवचनं तु अतिशोभनम् आसीत्। अस्माकं कृते कठिनं भवति यतो हि वयं सर्वे एतेषु शास्त्रेषु कृतभूरि परिश्रमाः न स्मः। तथापि गुरूणां कृते धन्यवादान् वितनोमि, ये यत् ते बहु संग्रहं कृत्वा अस्माकं ज्ञानवृद्धेः कारणं जाताः। अत्र संयोजनं कुर्वन्ति श्रीमन्त जयराम मिश्रमहाभागाः। एते उत्साहिनः दर्शनशास्त्रे कृतभूरि परिश्रमाः। प्रायशः मया मन्यते ते बोधुं पारयन्ति इति, किन्तु अस्माकं तत्र बोधः बहु काठिन्येन भवति। एवं च अत्र प्रातस्मरणं कृतवन्तः केरलतः संयोजिताः नम्बूद्रिमहाभागाः, तेभ्यः धन्यवादान् वितनोमि। एवं च अस्माकं गुरवः आधारपुरुषाः श्रीमन्त प्यारीमोहन पट्टनायक महोदयाः अति अल्पकालेन यत् बोधितं, अस्माकं बोधः भवतु वा न भवतु, किन्तु एतस्य विषयस्य कृते केवलम् 40 निमेषाः मया स्वीक्रियते, अधिकं न भवति। इतोपि अधिकसमयः दीयते चेत् समीचीनं भवति इति मम विचारः। गुरुवराणां कृते धन्यवादान् वितनोमि। एवं च इदानीम् एतत् उक्त्वा विरमामि। सर्वेभ्यः पुनश्च नमः। धन्यवादाः श्रीमन्तः नन्दमहाभागाः। भवन्तः सुष्ठुतया धन्यवादार्पणपर्वस्य परिचालनं कृतवन्तः। अतो भवतः कृतेपि स्वामी विवेकानन्द लोकसंसद पक्षतः मत्पक्षतश्च सकृतज्ञतां विज्ञापयामि। अधुना शान्तिपाठेन साकं कार्यक्रमस्य समाप्तिं करिष्यामः। अथ शान्तिपाठ। ॐ सं न मित्रः सं वरुणः सं नो भवत्यर्जमां सं नो इन्द्रो बृहस्पतेः सं नो विष्णुरुक्रमाः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः
शांतिः। इति सं सर्वेभ्यो नमो नमः।